हरिः ॐ श्रीगुरुभ्यो नमः। श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। हरिः ॐ। अथ श्रीसूक्तम्। ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ताम आवहज्जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रेत्मा देवी जुषदां कांसोऽस्मितां हिरण्यप्राकारामाद्राज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवह्नां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां ऋणे। आदित्यवह्ने तपसोऽधिजातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमूर्तिं दधातु मे। क्षिप्तिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतमसमर्थिं च सर्वानिर्नुद मे गृहात्। गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरेकं सर्वभूतानां तामिहोपह्वये श्रियम्। मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनागुं रूपमन्नस्य मयश्रेश्रयतां यशः कर्तवेन प्रजा भूत्वा मयसम्भवकर्थमा श्रियं वासय मे कुले मातरं पद्ममालिनीम्। आपसृजन्तु स्निग्धानि चक्लीतवस मे गृहे निजदेवीं मातरं श्रियं वासय मे कुले। आद्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आद्रां यक्करणीं ज्येष्ठीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावहज्जातवेदो लक्ष्मीमनुपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्यो स्वान् विन्देयं पुरुषानहम्। यस्य च प्रयतो भूत्वा जुहुयाद्याच्यमन्वहम् श्रियः पञ्चदशश्चञ्च श्रीकामः सततं जपेत्। आनन्दः कर्दमश्चैव चिक्लीति इति विश्रुताः ऋषयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवता। पद्मासने पद्मौरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षीं येन सौख्यं लभाम्यहम्। अश्वदायी च गोदायी धनधायी महाधने धनं मे जुषतां देवे सर्वकामार्थसिद्धये। पुत्रपौत्रधनं धान्यं हस्तश्वाजा विगोरथं प्रजानां भवसि माताम् आयुष्मन्तं करोतु माम्। चन्द्राभां लक्ष्मीर्मीशानां सूर्याभां श्रियमीश्वरीं चन्द्रसूर्याग्निवर्णाभां श्रीमहालक्ष्मीमुपास्महे। धनमग्निर्धनं वायो धनं सूर्यो धनं वशुः धनमिन्द्र बृहस्पतिर्वरुणं धनमश्नुते। वैनतेय सोमं पिब सोमं पिबदवृतः। सोमं धनुष्य सोमिना मह्यं ददातु सोमिनः। न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः। भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तु ते विभावरि दिवो अभ्रश्य विद्युतः। रोहन्त सर्वबीजान्यवब्रह्मद्विषो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं मय सन्निधस्त्वा। या सा पद्मासनस्तां विपुलकटितटी पद्मपत्रायताक्षीं। गम्भीरावर्तनाभिस्तनभरणमितां शुभ्रवस्तोत्तरीयां। लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः। नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं। आसीभूतसमस्तदेववनितां लोकैकदीपाङ्कुराम्। श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। शुद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती। श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्न मम सर्वदा। पराङ्कुशौ पाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां। फलार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमाम्बां जगदीश्वरीं ताम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके। शरण्ये त्र्यम्बके देवी नारायणि नमोऽस्तु ते। ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात्। श्रीभूशक्त्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो नीला प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः।